श्री गणेशाय नमः। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतम नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतम नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः
जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्रीविष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्रीविष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र।
अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः
माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः
दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् श्रीविष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः
नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनम् सर्वसम्पत्करं सौम्यं महापातकनाशनम् प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनम् सर्वसम्पत्करं सौम्यं महापातकनाशनम् प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः
कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्रीविष्णुदेवार्पणमस्तु। अथ श्री विष्णु अष्टोत्तर शतनाम स्तोत्र। अष्टोत्तर शतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देयो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः
सौम्यः सौम्यव्रतः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाम् अष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनम् सर्वसम्पत्करं सौम्यं महापातकनाशनम् प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। श्री विष्णुदेवार्पणमस्तु।